अनादिरागे गोविन्द सर्वकारणकारणम् चिन्तामणि प्रकर सद्मसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रशत सम्भ्रम सेव्यमानम् गोविन्दमादिपुरुषम् तमहं भजामि वेणुं वनन्दमरविन्ददलायताक्षम् बर्हावतां समसिताम्बुधसुन्दराङ्गम् कन्दर्पकोटिकमनीय विशेषशोभम् गोविन्दमादिपुरुषम् तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नागदम् प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितं नियतः प्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्नास्तु कोटिशतवत्सर सम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानाम् सोऽप्यस्ति यत्र पदचिन्त्य विचिन्त्य दत्ते गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटि यच्छक्तिरस्ति जगदण्डचरायतन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थम् गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तदैव सम्प्राप्य रूपमहिमासनयानभूषाः सूक्तैर्यमेव निगमः प्रतिदैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्युरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधाधिविभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि मायाहि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलारितेन भुवनानि जयत्ययश्चं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजताम्नि तले च तस्य देवी महेश हरिनामसुतेषु तेषु ते ते प्रभावनिजया विहिताश्रयेण गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थिति प्रलय साधन शक्तिरेका छाये मयस्य भुवनानि विभक्ति दुर्गा
इच्छानुरूपमपि यस्य सचेतसा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यदा विकारविशेषयोगात् संजायते न हि ततः पृथगस्ति हेतुः यशम्भुतामपि तदा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरे महिदशान्तरमभ्युपेत्य दीपायते निर्दहेतु समानधर्मा यस्तादृगे परिचरिष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगान् निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्वैकनिश्वसितकालमतावलम्ब्य जीवन्ति नोमविरजा जगदण्डनाथा विष्णुर्महान् स यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि आस्वान्यता स्म सकलेषु गिरेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगानि युगाय पुम्बा द्वन्द्वे प्रणामसमये शरादिरागः विज्ञानियन्तु बलमस्य जगद्वयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महे गगनमम्बुमरुचिश्च कालस्थलात्ममनसीति जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेष सविता सकलग्रहाणां गाया समस्तसुरमूर्तिविशेषवेगः यस्याग्नया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्तपापनिचयः श्रुतयस्तपांसि ब्रह्मादिकीटपटकावलयश्च जीवः यद्दत्तमात्रविभवः प्रकटप्रभावात् गोविन्दमादिपुरुषं तमहं भजामि यस्वेन्द्रगोपमतवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजम् गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजः प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेन्द्रभावैः संचिन्त्य तस्य सदृशिन्तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियः कान्ताकान्तहारपुरुषकल्पतरो द्रुमा भूमिश्चिन्तामयी घनमयी तुभयममृतम् कलागानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि कथाकाव्यमपि च स यत्र क्षीराब्धिः स्रवति सुरभीर्यश्च सुमहात् येषाज्ञातो वा व्रजति गभीरत्रापि समया भजे श्वेतद्वीपं तमहमिह गोलोकगितियम् विरन्दस्ते सन्तः क्षितिविराचारा गणगिपये हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे అర్థం కాలే कृष्ण चैतन्य
प्रभु नित्यानंद श्री अद्वैत गदाधर शिव सदि गौर भक्त वृंदा ఆటో బుక్ చేస్తాను.
కృష్ణ కృష్ణ Jara
ललिता हिरण्यकशिपो तनुभृङ्गा केशवदेता नरहरिरूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय केशवदेता नरहरिरूपा जय जगदीश हरे जय जगदीश हरे जय जगदीश మిడిల్ సైడ్ ఏందని ఉన్నప్పుడు కూడాను జ్ఞానాన్ని కలిగించే విధంగా Govinda Jaya Jaya Gopala Jaya Jaya
ईश्वरः परमः कृष्णः सच्चिदानन्द विग्रहः अनादिर्गोविन्दः सर्वकारण कारणम् चिन्तामणि प्रकर सद्मसुकल्पवृक्ष लक्षावृतेषु सुरभीर विपालयन्तम् लक्ष्मी सहस्रशत सम्भ्रम सेव्यमानम् गोविन्दमादिपुरुषम् तमहं भजामि वेणुं क्वणन्तमरविन्ददलायताक्षम् बर्हावसांसमसिताम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमनीय विशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितं नियतः प्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्तास्तु कोटिशतवत्सर सम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रभवसिंह विचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिम् यश्चक्षिरस्ति जगदण्डजयाय दन्तः अण्डान्तरस्थ परमाणुचयान्तरस्थम् गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितर्यो मनुजस्तदैव सम्प्राप्य रूपमहिमासनयानभूषा सूक्तैर्यमेव निगमः प्रहितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय रस प्रतिभाविताभिः ताभिर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्छुरितवटानि सूते त्रैगुण्यतद्विषय वेद विधायमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि
ఆనంద చిన్మయ రసాత్మతయా మనస్సు యః ప్రాణినాం ప్రతిఫలం స్మరతాముపేత్య లీలాయితేన భువనాని జయత్యజస్రం గోవిందమాది పురుషం తమహం భజామి గోలోకనామ్ని నిజధామ్ని తలే తస్య దేవీ మహేశ హరిధామ సుతేషు తేషు ते ते ప్రభావ నిచయా విహితాశ్చ येन గోవిందమాది పురుషం తమహం భజామి సృష్టి స్థితి ప్రళయ సాధన శక్తి రేఖా ఛాయే వయస్య భువనాని విభర్తి దుర్గా ఇచ్ఛానురూపమపి యస్య సచేష్టతే సా గోవిందమాది పురుషం తమహం భజామి క్షీరం యదా దతి వికార విశేష యోగాత్ సంజాయతే నహి తతః పృథగస్తి హేతోః యః శంభుతామపి తథా సముపైతి కార్యాత్ గోవిందమాది పురుషం తమహం భజామి దీపాచిరేవ హి దశాంతరమభ్యుపేత్య దీపాయతే వివృత హేతు సమాన ధర్మా